ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम राणी लक्ष्मीनरसिंहशास्त्री। अहं तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठे व्याकरणविभागे आचार्यरूपेण कार्यं कुर्वन् अस्मि। अहमिदानीं महाभाष्ये तृतीये आह्निके युको गुणवृद्धि इति सूत्रे विग्रहणप्रयोजनानि अधिकृत्य यथा भाष्यं प्रस्तोतुमिच्छामि। अत्र इकः इति षष्ठ्यन्तस्य अनुकरणमिति, युको गुणवृद्धि सूत्रे इकः इत्यस्य प्राधान्यं किं वर्तते इति एतौ द्वौ अंशौ आधारीकृत्य इदानीम् अत्र प्रस्तावः क्रियते। तत्र एते अंशाः क्रमशः विचारार्हाः भवन्ति। युको गुणवृद्धि सूत्रस्य अर्थः कः, विग्रहणं किमर्थमिति प्रश्नः, तस्य प्रश्नस्य कः आशयः इति निरूपणम्, अनन्तरम् आकारस्य गुणनिवृत्त्यर्थम्, एवं सन्ध्यक्षरस्य गुणनिवृत्त्यर्थं, व्यञ्जनस्य गुणनिवृत्त्यर्थमिति एतेषाम् अंशानां निरूपणम्, एवं प्रयोजनानि क्रमशः निरूप्य अन्ते तावत् सिद्धान्तरूपेण किं प्रयोजनम् अस्य विग्रहणस्य वर्तते इति एते अंशाः इदानीम् अत्र विचारार्हाः भवन्ति। युको गुणवृद्धि इति एतत् तृतीयं सूत्रं भवति। वृद्धिरादैश्च अदेङ्गुणः युको गुणवृद्धि इति सूत्रक्रमः। महाभाष्यकारः वृद्धिरादैश्च सूत्रं सम्पूर्णं व्याख्याय अदेङ्गुणः इति सूत्रं परित्यज्य पुनः युको गुणवृद्धि सूत्रविषये विचारं कृतवान्, महाभाष्यस्य विचारं कृतवान्। तत्र इकः गुणवृद्धि इति पदविभागः, गणश्च वृद्धिश्च गुणवृद्धि इति इतरेतरयोगद्वन्द्वसमासः। तत्र चार्थे द्वन्द्वः इति सूत्रेण चतुर्षु अर्थेषु द्वन्द्वसमास अर्हता वर्तते। तथापि इतरे तत्र समुच्चय अन्वाचय इतरेतरयोगसमाहाराः चार्थाः इति चकारस्य चतुरः अर्थान् निरूप्य तत्र द्वयोः एव अर्थयोः, नाम इतरेतर समाहारार्थे इतरेतरयोगार्थे एव समुच्चय अन्वाचय इतरेतरयोग समाहारार्थेषु चतुर्षु केवलम् अर्थद्वये एव समासः भवति, इतरयोः अर्थयोः समासः नास्ति, अनभिधानात् इति समासनिषेधः अपि विहितः। प्रकृते अत्र इतरेतरयोगद्वन्द्वसमासः चार्थे द्वन्द्वः इति सूत्रेण। इकः इति षष्ठ्यन्तशब्दः स्वरूपपरः नपुंसकलिङ्गः प्रथम एकवचनान्तः। यद्यपि इकः इति षष्ठ्यन्तम् इत्यपि अस्माभिः ग्रहीतुं शक्यते, तथापि अत्र तावत् सूत्रार्थम् अनुसृत्य गुणः वृद्धिः यत्र विधीयते तत्र गुणवृद्धि द्वौ अपि इकः एव प्रवर्तेते इति बोधनार्थम् इकः इति षष्ठ्यन्तपदस्य आवश्यकता वर्तते। अतः अत्र इकः इति षष्ठ्यन्तशब्दः स्वरूपपरः नपुंसकलिङ्गः प्रथम एकवचनान्तः। एकस्थिति शब्दात् सुप्रत्यये तस्य समो नपुंसकात् इति सूत्रेण लुकि सकारस्य ऋत्वविसर्गयोः इकः इति रूपं भवति। यदि इक् शब्दः युकोणिचि इत्यादिषु इक् इति प्रथमान्तः शब्दः अस्माभिः स्वीक्रियते, इक् इति प्रत्याहारः इति, तस्मात् षष्ठीविभक्तौ इकः इति रूपं युकोणिचि इत्यादिषु स्वीकृतं वर्तते। तथापि अत्र तावत् षष्ठ्यन्तस्य अनुकरणवाचकः अयं शब्दः स्वरूपपरः इति इकः इकस्इति शब्दात् पुनः सुप्रत्ययः क्रियते। तस्य सुप्रत्ययस्य समोन्नपुंसकात् इति सूत्रेण लुग् भवति। एवञ्च पुनः इकस्इति शिष्यते, सकारस्य ऋत्वविसर्गयोः इकः इति रूपं भवति। नायं शब्दः षष्ठ्यन्तः किन्तु प्रथमान्तः स्वरूपपरः। तर्हि इदानीम् आशंका जायते, सकारान्तशब्दानां पुंलिङ्गे प्रथमैकवचने अत्वसन्तस्य च धातोः इति सूत्रेण दीर्घः प्रवर्तते। यथा वेधस शब्दस्य वेधाः वेधसौ वेधसः, एवं सुमनस् शब्दस्य सुमनाः सुमनसौ सुमनसः, तत्र यथा सुमनस् इत्यत्र प्रथमा विभक्तौ सुप्रत्यये अत्वसन्तस्य च धातोः इति सूत्रेण दीर्घः प्रवर्तते। एवं व्याधशब्दस्य प्रथमा विभक्तौ दीर्घः प्रवर्तते।
तद्वत् इकस्सिति सकारान्त शब्दात् सुप्रत्यये कृते अत्रापि दीर्घः कर्तव्यः, तर्हि दीर्घः कथं न भवति इत्याशंका जायते। तथापि अत्र सुप्रत्ययस्य समोन्नपुंसकात् इति लुकालुप्तत्वात् सुप्रत्ययपरकत्वं नास्ति। तर्हि यत्र प्रत्ययस्य लोपः जायते तत्र प्रत्ययलोपे प्रत्ययलक्षणमिति सूत्रेण प्रत्ययलक्षणमाश्रित्य कार्याणि क्रियन्ते। तद्वदत्रापि प्रत्ययलक्षणमाश्रित्य दीर्घः कर्तुं शक्यते एव खलु इति चेत् अत्र तु नलुमताङ्गस्य इट् सूत्रेण प्रत्ययलक्षणनिषेधः वर्तते। अतः प्रत्ययपरकत्वं नास्ति। प्रत्ययपरकत्वाभावात् अत्वसन्तस्य च धातोः इट् सूत्रेण दीर्घोऽपि न प्रवर्तते। अस्मिन् सूत्रे वृद्धिरादैचिति सूत्रात् वृद्धिरिति, आदेङ्गुणः इति सूत्रात् गुण इति च अनुवर्तते। यत्र विधीयेते तत्र उपतिष्ठते इत्यादि पदानाम् अध्याहारः अत्र कर्तव्यः। एवञ्च गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तं पदमुपतिष्ठते इति सूत्रार्थः आगच्छति। यत्र साक्षात् स्थानेन निर्दिष्टः सार्वधातुकार्धधातुकयोः सिचुवृद्धिः परस्मैपदेषु इत्यादिषु तत्रैव इयं परिभाषा प्रवर्तते, न तु अचोयणिति इत्यादौ तत्र स्थाननिर्देशात्। एवञ्च स्थाननिर्देशः यत्र नास्ति तत्रैव अस्य सूत्रस्य प्रयोजनं भवति। तत्र तत् कार्यं गुणरूपकार्यं वा वृद्धिरूपकार्यं वा इकः प्रवर्तते इति अनेन सूत्रेण बोध्यते। यत्र विधीयेते इत्युक्त्या वृद्धिर्यस्याचामादिः तद्वृद्धम् इत्याद्यनुवादे इकः इति नोपतिष्ठते। कुतः इति चेत् अनुवादे परिभाषाणाम् अनुपस्थितेः। अनुवादे परिभाषाणाम् इत्यस्य अनूद्यमानविशेषणेषु इत्यर्थः। विधौ परिभाषोपतिष्ठते नानुवादे इत्य परिभाषा वर्तते। अतः यत्र तु स्थानिनिर्देशः कृतः तत्र इदं सूत्रं न प्रवर्तते। यथा त्यदादीनामः इति सूत्रेण त्यदादीनाम् अकारः विहितः। अत्रापि त्यदादीनाम् अः इति अकारः विहितः इति हेतोः अत्र इकः इत्यस्य उपस्थितिः नास्ति। एवमेव दिव औ इत्यादौ अपि नेदमुपतिष्ठते तत्र गुणवृद्धिशब्दयोः अश्रवणात्। एवञ्च किम् आगतमिति चेत् यत्र गुणवृद्धिशब्दौ उच्चार्य गुणो वा वृद्धिर्वा विधीयते तत्रैव इकः इति षष्ठ्यन्तपदस्य अनुवृत्तिः तत्र भवति, अधिकारः तत्र भवति। एवं यत्र स्थानिनिर्देशः क्रियते तत्र तावत् स्थानिनिर्देशः कृतः इति हेतोः तत्रापि अनेन सूत्रेण इकः इत्यस्य उपस्थितिः तत्र न भवति। यथा अचोयणिति इत्यत्र अचः इति निर्दिष्टः, अतोबधायः इत्यत्र अतः इति स्थानिनिर्दिष्टः। एवञ्च यत्र स्थानिनिर्देशः क्रियते तत्र इदं सूत्रं न प्रवर्तते। एवं गुणशब्देन वृद्धिशब्देन च यत्र विधीयते तत्रैव इदं सूत्रं प्रवर्तते। यत्र गुणवृद्धिशब्दौ अनुच्चार्य केवलम् अकारः भवति अथवा औकारः भवति अथवा आकारः भवति यावन् रूपेण जदादीनामः दिवौत् इत्यादिषु यत्र वर्णमात्रं विधीयते न तु गुणवृद्धिशब्देन उच्चारणं तत्रापि नेदं सूत्रं प्रवर्तते। एवञ्च युको गुणवृद्धि सूत्रं यत्र स्थाननिर्देशः नास्ति एवं वर्णनिर्देशः नास्ति तत्रैव गुणशब्द वृद्धिशब्दौ उच्चार्य यत्र विधानं गुणवृद्ध्योः विधानं प्रवर्तते क्रियते तत्रैव इदं सूत्रं प्रवर्तते। सा च गुणः सा च वृद्धिः इकः भवति इति अनेन सूत्रेण सूत्रार्थः बोध्यते। अनेन सूत्रेण उपस्थापितम् इकः इति पदं च संभवति सामानाधिकरण्ये इगन्तस्याङ्गस्य इत्यादि क्रमेण सम्बध्यते। मिदेर्गुणः मृजेर्वृद्धिः इत्यादौ तु सामानाधिकरण्य असम्भवात् मिदिमृज्योः अवयवस्य इकः इत्यादि क्रमेण वैयथकरण्येनापि सम्भवति। तत्र सार्वधातुकार्धातुकयोः इत्यादिषु इकः अङ्गस्य इति सूत्रम् अधिक्रियते। सार्वधातुकप्रत्यये परे अथवा अर्धधातुकप्रत्यये परे अङ्गस्य गुणः स्यात् इत्यर्थः उच्यते।
तर्हि अङ्गस्य इति षष्ठ्यन्तं भवति इति कृत्वा अनेन सूत्रेण इकः इति तत्र उपस्थितं भवति। इकः इत्यपि षष्ठ्यन्तम् अङ्गस्य इत्यपि षष्ठ्यन्तम् इति हेतोः सामानाधिकरण्यं पुरस्कृत्य इगन्तस्याङ्गस्य इत्यर्थः आगच्छति। यत् सामानाधिकरण्यस्य अवकाशः नास्ति, तत्र यथा मिदेर्गुणः इत्यत्र मिदधातोः गुणः भवति इति चेत् मिदधातोः अन्त्यः दकारः भवति, इक् न भवति इति कृत्वा तत्र अन्त्यस्य इकः इति वक्तुं न शक्यते इति कृत्वा एवं मृजेर्वृद्धिः इत्यत्रापि मृजुधातोः वृद्धिः भवति इत्युच्यते चेत् मृजुधातोः अन्त्यस्य जकारस्य वृद्धिः नैव कर्तुं शक्यते इति हेतोः तत्र वैयधिकरण्येन मिदधात्ववयवः यः इक् एवं मृजुधात्ववयवः यः इक् तस्य इकः वृद्धिः कर्तव्या इत्यावन् रूपेण संभवति सामानाधिकरण्ये सामानाधिकरण्येन, यत्र सामानाधिकरण्यं न संभवति तत्र वैयधिकरण्येन च अन्वयः उच्यते। भाष्ये अस्मिन् सूत्रविषये एवं विचारः कृतः। आदौ इग्रहणं किमर्थम् इत्याशङ्क्य आर्त्सन्ध्यक्षरव्यञ्जननिवृत्त्यर्थम् इति समाहितम्। तत्र इग्रहणं किमर्थम् इति प्रश्नस्य अयमाशयः। वक्ष्यमाणज्ञापकादिना आकारादिनिरासात् एक एव गुणवृद्धिः भविष्यतः इति किमपि विशिष्टं प्रयोजनम् अस्ति वा इति सन्देहः, अथवा गुणवृद्धिग्रहणस्य उत्तरत्र निषेध्यसमर्पणाय आवश्यकत्वेपि इक्पदस्य इकः स्थाने इत्यर्थार्थम् आवश्यकत्वेपि योगविभागविषयकोऽयं प्रश्नः इति। तस्य समाधानम् इग्रहणम् आर्त्सन्ध्यक्षरव्यञ्जननिवृत्त्यर्थम् इति। इग्रहणम् आकारादीनां स्थानित्वस्य निवृत्त्यर्थं, सन्ध्यक्षरनिवृत्त्यर्थं, व्यञ्जननिवृत्त्यर्थं च क्रियते। आकारनिवृत्त्यर्थं यथा या ता वाता या प्रापणेति धातोः कर्त्रर्थे नूल् तृचौ इति सूत्रेण तृच् प्रत्यये या तृ इति स्थिते तृप्रत्ययस्य आर्धधातुकं शेषः इति सूत्रेण आर्धधातुकसंज्ञायां सार्वधातुकार्धधातुकविभक्ति सूत्रेण गुणः प्राप्नोति। प्रकृते युको गुणवृद्धि इति सूत्रे इकः इति पदस्य अभावात् स च गुणः अविशेषेण या इत्यत्र आकारस्यापि प्राप्नोति। आकारस्य गुणः कः प्रवर्तते, यतः गुणसंज्ञा तावत् आदिं वर्णानामेव भवति। तत्र अकारस्य कण्ठस्थानम्, एकारस्य एदैतोः कण्ठतालु इति कण्ठस्थानम्, ओकारस्य तावत् ओष्ठस्थानम्, ओदौतोः कण्ठोष्ठम् इति ओष्ठस्थानम्। एवञ्च इदानीम् आकारस्य स्थानिनः एतेषु त्रिषु वर्णेषु कः वर्णः कर्तव्यः इति चेत् तत्र स्थानसाम्यं पुरस्कृत्य आकारस्य गुणः अकारः प्राप्नोति। तथा च याता इति रूपं तु नैव सिद्ध्यति, अनिष्टरूपमपि स्यात्। तद्वारणार्थम् इकः इति ग्रहणम् आवश्यकम्। तथा च किं भवति, सार्वधातुकार्धधातुकविभक्ति सूत्रेण यः गुणः विधीयते स च गुणः इकः कर्तव्यः इत्यर्थः आगच्छति। या इत्यत्र अयं धातुः आकारान्तः न तु इगन्तः इति कृत्वा या धातोः आकारस्य गुणस्य प्राप्तिरेव नास्ति, याता वाता इति रूपाणि सिद्ध्यन्ति। एवं सन्ध्यक्षरनिवृत्त्यर्थमपि इग्रहणम् आवश्यकं भवति। यथा ग्लायति म्लायति, ग्लै म्लै हर्षक्षये इति धातु ये वो ऐ औ एतेषां वर्णानां सन्ध्यक्षराणि इति व्यवहारः। तत्र ग्लै धातोः लटि तिपि शपि ग्लै आति इति स्थिते शपः सार्वधातुकत्वात् सार्वधातुकार्धधातुकविभक्ति सूत्रेण गुणः प्राप्नोति। किन्तु अत्र ऐकारोच्चारण सामर्थ्यात् गुणो न भवति इति चेत् न। एचां द्विमात्रत्व अविशेषात् प्रयत्नाधिक्यात् एकारोपदेशेऽपि एकारः गुणः स्यात्। अतः तादृश गुणवारणार्थम् इग्रहणम् आवश्यकम्। एकारस्य ग्लै इत्यत्र ऐकारस्य इक्त्वाभावात् गुणो न भवति। ऐकारस्य एचोयवायावः इत्यायादेशे ग्लायति म्लायति इत्यादि रूपाणि सिद्ध्यन्ति। एवञ्च सन्ध्यक्षराणां गुणनिवृत्त्यर्थमपि इग्रहणम् आवश्यकं भवति। सन्ध्यक्षराणि नाम ये वो ऐयौ वर्णाः। ग्लायति इत्यत्र ग्लै इत्यत्र ऐकारस्य तस्मात् लटि तिपि शपि ग्लै आति इति स्थिते इदानीम् अकारस्य आर्धधातुकत्वात्
ग्लै इत्यत्र ऐकारस्य गुणः कर्तव्यः, स च गुणः ऐकारस्य स्थाने यकारोऽपि कर्तुं शक्यते इति ग्लायतीतिरूपं नैव सिद्ध्यति। एवञ्च ग्लायतीतिरूपसाधनार्थं इको गुणवृद्धि सूत्रे इकः इति पदं वर्तते चेत् तर्हि इकः एव गुणो वा वृद्धिर्वा भवति इति कथनेन अत्र ग्लै इत्यत्र ऐकारः इक् न भवति इति हेतोः अत्र गुणः वा अत्र गुणः न प्रवर्तते। एवञ्च एचैवायावः इति सूत्रेण आयादेशः प्रवर्तते, ग्ला इति रूपं सिद्ध्यति। एवं व्यञ्जननिवृत्त्यर्थं यथा उम्भिता उम्भितुम् उम्भितव्यम् इति उम्भपूरणे धातुः तौदादिकः, तस्मात् कर्तर्थे नूल् तृचौ इति सूत्रेण तृच् प्रत्यये तृचः आर्धधातुकत्वात् आर्धधातुकस्य ड्वलादे इति सूत्रेण इडागमे उम्भु इतृ इति स्थिते इदानीं यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषया तृ इति प्रत्ययस्य इडागमः विहितः इति हेतोः इतृ इत्सहितस्य तृचः आर्धधातुकत्वात् सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः प्राप्नोति। तर्हि गुणः कः भवति? उम्भित्यत्र अन्त्यः वर्णः भकारः, तस्य भकारस्य गुणः अविशेषात् प्रवर्तमानः औष्ठ्यात् नाम भकारस्य उपपद्मानीया नाम ओष्ठौ इति ओष्ठस्थानं वर्तते। गुणेषु नाम आ ये वो इति वर्णेषु गुणः ओकारः अपि ओकारस्य ये दयितोः कण्ठतालु ओ दौतोः कण्ठोष्ठम् इति ओष्ठस्थानं वर्तते। अतः ओष्ठस्थानं साम्यं पुरस्कृत्य भकारस्य स्थाने ओकारः प्राप्नोति। ओकारवारणार्थं सूत्रे इग्रहणम् आवश्यकं भवति। कृते इग्रहणे भकारस्य इक्त्वाभावात् उम्भित्यत्र अन्त्यः भकारः स च इक् न भवति। अतः भकारस्य इक्त्वाभावात् गुणाभावे मेलने उम्भिता उम्भितम् इत्यादि रूपाणि सिद्ध्यन्ति। एवञ्च युको गुणवृद्धि इति सूत्रे इकः इति पदम् आकारस्य गुणवारणार्थं सन्ध्यक्षरस्य गुणवारणार्थं व्यञ्जस्य गुणवारणार्थम् आवश्यकम् इति प्रथमतः पूर्वपक्षिणा निर्धार्यते। किन्तु अनन्तरम् अन्यः पूर्वपक्षी एवं वदति, वस्तुतः यानि प्रयोजनानि भवता निर्दिष्टानि एतानि प्रयोजनानि ग्रहणस्य न भवन्ति। कुत इति चेत् तत्र भवद्भिः प्रथमतः याता वाता इत्यत्र तृच्प्रत्ययस्य आर्धधातुकत्वात् सार्वधातुकार्धधातुकः इति सूत्रेण आकारस्य गुणः अकारः प्राप्नोति। आकारस्य अकारे गुणे कृते याता इति रूपं न सिद्ध्यति। एवञ्च अत्र गुणवारणार्थं विग्रहणम् आवश्यकं भवति इति भवद्भिः प्रतिपादितं, किन्तु आकारस्य गुणः न भवति इति ज्ञापनं करिष्यामः। एवञ्च आकारस्य गुणनिवृत्त्यर्थेन तावत् विग्रहणस्य आवश्यकता नास्ति। आचार्य पाणिनिमहर्षेः प्रवृत्तिः ज्ञापयति न आकारस्य गुणो भवति इति। यथा आतोनुपसर्गे कः इति सूत्रेण पाणिन्याचार्यः आदन्ताद्धातोः अनुपसर्गे उपपदे कप्रत्यय विधानं करोति आचार्यः। एवञ्च यथा गोदः कब्बलदः इत्युदाहरणानि। गाः ददाति इत्यर्थे गोशब्दे उपपदे डुदायि दाने इति धातोः अयं धातुः आकारान्तः भवति इति हेतोः उपसर्गभिन्ने गोशब्दे उपपदे तत्र कप्रत्ययः क्रियते। गोदा प्लस् का इत्यत्र ककारस्य लशक्वद्धतिते इति सूत्रेण इत् संज्ञा भवति। एवञ्च अनुबन्धलोपे गोदा आ इति भवति। इदानीम् अत्र कप्रत्यये ककारः इत्संज्ञारूपेण पाणिन्याचार्येण स्थाप्यते। किमर्थं? यतः आ इत्येव प्रत्ययः भवतु, अप्रत्यये कृतेपि गोदा आ इति स्थिते अप्रत्ययस्य आर्धधातुकत्वात् सार्वधातुकार्धधातुकः इति सूत्रेण दा इत्यत्र आकारस्य गुणे अकारे कृते गोदा आ। इदानीम् अतो गुणे इति पररूपे गोदः इति सिद्ध्यति, किन्तु पाणिन्याचार्यः अत्र कप्रत्ययविधानं कृतवान्। कित्वस्य किं प्रयोजनमस्ति इति चेत् आतो लोप इति च इति सूत्रेण अजाद्योः आर्धधातुकयोः किङ्दिटोः परयोः
आतोलोपस्यात् सूत्रार्थः। एवञ्च अत्र धाधातोः आकारस्य किं आतोलोपडिचायट् सूत्रेण लोपे गोदः इति रूपं भवति इति आकारस्य लोपसाधनार्थं कप्रत्यये कित्वं साधितम् अस्ति। किन्तु आतोलोपः अत्र पाणिन्याचार्यः गोदः इति लोपसाधनार्थं कप्रत्यये कित्वं विधाय कित्वात् आकारलोपं विदधाति। किन्तु अत्र कित्वाभावेपि अकाररूपप्रत्यये कृतेपि पररूपे कृते गोदा इत्यत्र आकारस्य गुणं कृत्वा अनन्तरं पररूपे कृते गोदः इति सिद्ध्यत्येव। तर्हि कित्वस्य किं प्रयोजनमस्ति? अतः कित्वं व्यर्थीभूय अतः तर्हि कप्रत्यये कित्वं व्यर्थमेव स्यात्। अतः कित्वं व्यर्थीभूय आकारस्य न गुणः इति ज्ञापयति। तदा गुणाभावे कित्वात् आलोपे गोदः कम्बलदः इति रूपाणि सिद्ध्यन्त्येव। एवञ्च विग्रहणस्य प्रथमं यत् प्रयोजनम् आकारस्य गुणवारणं तत् निराकृतमेव भवति। एवं सन्ध्यक्षराणां गुणवारणार्थमपि इकः इति पदम् अनावश्यकमेव भवति। यतः ग्लै म्लै धात्वोः ऐकारस्य यदि गुणेन एकारः एव स्यात् तर्हि प्रक्रियालाघवार्थम् एकारमेव उपदिशेत् पाणिन्याचार्यः। किन्तु ग्लै म्लै इति ऐकारान्तरूपेण उपदेशः व्यर्थः स्यात्। अतः उपदेशसामर्थ्यात् सन्ध्यक्षराणां गुणो न भवति इति निरूप्यते। एवञ्च सन्ध्यक्षरनिवृत्त्यर्थमपि विग्रहणम् आवश्यकम् इति यत् प्रयोजनम् उक्तं तदपि निराकृतमेव भवति। एवं तृतीयं प्रयोजनं वर्तते उम्भिता उम्भितमित्यत्र उम्भुधातोः भकारस्य ओकाररूपगुणवारणार्थं विग्रहणम् आवश्यकम् इति यदुक्तं तदपि अनावश्यकमेव भवति। एवञ्च व्यञ्जनवर्णानां गुणवारणार्थं विग्रहणम् इति यदुक्तं तदपि अनावश्यकमेव। यतः पाणिन्याचार्यप्रवृत्तिः ज्ञापयति न व्यञ्जनस्य गुणो भवति इति। तद्यथा उपसरजः मन्दुरजः इत्यादि रूपसाधनार्थं पाणिन्याचार्यः जनेर्डः इति सूत्रेण सप्तम्यन्ते उपपदे जनि प्रादुर्भावे डप्रत्यये डकारस्य चुटु इति सूत्रेण इत्संज्ञा तथा लोपः प्रवर्तते, आकारः शिष्यते। उपसर जन् आ इति जाते डप्रत्यये डित्वसामर्थ्यात् टेः इति सूत्रेण टिलोपः भवति। मन्दुरजः इत्यादि रूपाणि भवन्ति। यदि व्यञ्जनस्य गुणः स्यात् तर्हि मन्दुरा जन् आ इत्यत्र नकाररूपव्यञ्जनस्य अर्धमात्रिकस्य गुण अभावात् एकमात्रिके अकारे कृते मन्दुरा ज आ इति जाते त्रयाणामपि अकाराणाम् अतो गुणे इति पररूपेण अकारे मन्दुरजः इति रूपे सिद्धे डप्रत्यये डित्वं व्यर्थीभूय एवं ज्ञापयति न व्यञ्जनस्य गुणो भवति इति। प्रकृते मन्दुरा जन् आ इत्यत्र गुणाभावे डित्वात् टिलोपे मन्दुरजः इति रूपं सिद्ध्यत्येव। एवञ्च व्यञ्जनस्य गुणवारणार्थं विग्रहणम् अनावश्यकमिति ज्ञायते इति विग्रहणस्य यानि त्रीणि प्रयोजनानि प्रथमं निरूपितानि तानि निराक्रियन्ते। पुनः विग्रहणस्य प्रयोजनव्यवस्थापनार्थं सिद्धान्तिना प्रयत्नः क्रियते। तत्र प्रथमतः त्रीणि प्रयोजनानि उक्तानि यातावाता एवं ग्लायति म्लायति उम्भिता उम्भितुम् इति क्रमरूपेण आकारस्य व्यञ्जन गुणवारणार्थम्। एवञ्च विग्रहणस्य पूर्वं प्रयोजनत्रयं निरूपितमस्ति। यातावाता इत्यत्र आकारस्य गुणनिवृत्त्यर्थम्, एवं ग्लायति म्लायति इत्यत्र ऐकारस्य गुणनिवृत्त्यर्थम्, उम्भिता उम्भितम् इत्यत्र भकारस्य गुणनिवृत्त्यर्थम्, इकः इति पदम् इको गुणवृद्धि सूत्रे आवश्यकं भवति इति प्रथमं प्रतिपाद्य अनन्तरम् अत्र गुणनिवृत्त्यर्थम् इकः इति पदस्य आवश्यकता नास्ति इति पुनः तस्य खण्डनमपि कृतं वर्तते। इदानीं पुनः इकः इति पदस्य आवश्यकता वर्तते
गुणनिवृत्त्यर्थम् आकारस्य गुणनिवृत्त्यर्थम् इकः इति पदस्य आवश्यकता वर्तते इति निरूपयितुं पुनः अत्र प्रयत्नः क्रियते। यथा गोदः कम्बलदः इत्यादि रूपसिद्ध्यर्थम् आतोनुपसर्गे कः इति सूत्रे कित्वस्य आवश्यकता नास्ति इति सत्यमेव, तथापि तत्र आकारस्य गुणे पररूपे च गोदः इति सिद्ध्यति। तथापि कित्वस्य उत्तरसूत्रे तुन्दशोकयोः परिमृजापनुदोः इति सूत्रे प्रयोजनं दृश्यते। तत्र तुन्दशब्दे उपपदे परिपूर्वकमृजुधातोः, शोकशब्दे उपपदे अपोपसर्गपूर्वकनुदुधातोः आलस्य सुखाहरणयोरिति वक्तव्यम् इति वार्तिकेन आलस्य सुखाहरणयोरर्थयोः कप्रत्ययो विधीयते। तुन्दं परिमार्ष्टि तुन्दपरिमृजः अलसः इत्युदाहरणं, यं शोकमपनुदति शोकापनुदः इत्यपि उदाहरणं तत्र दीयते। अत्र यदि अप्रत्ययः विधीयते तर्हि तुन्दपरिमृजः इति रूपं न भवति। कुत इति चेत् कप्रत्यये तावत् कित्वमस्ति, अतः यतः प्रत्यये परे गुणे प्राप्ते किङिति च इति सूत्रेण गुणनिषेधः कर्तव्यः। कितिङ् इति च प्रत्यये परे इको गुणवृद्धिनस्तः इति सूत्रार्थः। कित् प्रत्ययः परः भवति चेत् अनेन सूत्रेण गुणनिषेधः स्यात्। तुन्दपरिमृजः इति रूपं सिद्ध्यति। एवञ्च आतोनुपसर्गे कः इति सूत्रे कप्रत्ययस्य उत्तरसूत्रे अनुवृत्य तत्र कित्वस्य प्रयोजनं वर्तते इति हेतोः नैतत् कित्वम् आकारस्य गुणो न भवति इति ज्ञापने समर्थं न भवति। अतः याता वाता इत्यत्र आकारस्य गुणनिवृत्त्यर्थं विग्रहणम् आवश्यकमेव इति चेत् उच्यते। गापोष्टक् इति सूत्रेण पाणिन्याचार्येण गै शब्दे पापाने इति धातुभ्यां टक् प्रत्ययः विधीयते। अत्र टक् प्रत्यये अनुबन्धलोपे अकारः शिष्यते। यथा साम गायति इत्यर्थे सामन शब्दे उपपदे गै धातुः टक् प्रत्यये आदेश उपदेशे स्थिति सूत्रेण आत्वे सामगा आ इति जाते। इदानीम् आतो लोप इति च सूत्रेण आकारलोपे सामगः इति रूपं भवति। अत्र वस्तुतः टक् प्रत्यये कित्वस्य आवश्यकता नास्ति। टित्वस्य स्त्रीत्वविवक्षायां ङी प्रत्ययेन सामगीति रूपसिद्ध्यर्थम् आवश्यकत्वेपि कित्वं व्यर्थमेव भवति। कित्वाभावेपि सामगा आ इति स्थिते आकारस्य गुणेन अकारे पररूपे सामगः इति रूपं सिद्ध्यत्येव। एवञ्च टक् प्रत्यये विद्यमानं कित्वं व्यर्थीभूय आकारस्य गुणो न भवति इति ज्ञापयति। तथा च आकारस्य गुणनिवृत्त्यर्थं विग्रहणम् आवश्यकम् इति यत् प्रथमं प्रयोजनं कथितं तद्व्यर्थमेव भवति। एवं द्वितीयं यत् प्रयोजनं कथितं संध्यक्षराणां गुणनिवृत्त्यर्थम् इति तत्रापि विग्रहणम् अनावश्यकमेव भवति। यतः ग्लायते म्लायते इत्यत्र उपदेशसामर्थ्यात् गुणः एकारो न भवति। ननु यद्यत् संध्यक्षरस्य प्राप्नोति तत्तत् उपदेशसामर्थ्यात् बाध्यते इत्युच्यते चेत् ऐकारोच्चारणस्य अविकृतरूपश्रवणार्थत्वात् आयादयोपि तर्हि न प्राप्नुवन्ति इति चेत् तथा न। यं विधिं प्रत्युपदेशो अनर्थकः स विधिर्बाध्यते, यस्य तु विधेर्निमित्तमेव नासो बाध्यते। आयादेशस्य ऐकारः एव निमित्तमिति आयादेशो न बाध्यते। गुणञ्च प्रत्युपदेशः अनर्थकः, अतः सः विधिः बाध्यते। एवञ्च संध्यक्षरस्य गुणनिवृत्त्यर्थमपि विग्रहणम् अनावश्यकमेव भवति। व्यञ्जनानां गुणनिवृत्त्यर्थं विग्रहणम् आवश्यकम् इति प्रतिपाद्य जनेर्डः इति सूत्रे डप्रत्ययस्य डित्वसामर्थ्येन व्यञ्जनस्य गुणो न भवति इत्युक्तं। किन्तु मन्दुरा जन् आ इति स्थिते इको गुणवृद्धि इति सूत्रे इकः इति ग्रहणाभावे नकारस्य अकार एव कर्तव्यः इत्यत्र नियमाभावात् एकारः ओकारो वा प्रवर्तते इति चेत् आन्तर्यतः अर्धमात्रिकस्य नकारस्य तादृश अर्धमात्रिकस्य गुणस्य अभावात्
एकमात्रिकः अकारः एव क्रियते। न च अनुनासिकस्य नकारस्य स्थाने अनुनासिक अकारः स्यादिति वाच्यं। तथा अनुनासिके अकारे कृतेपि पुनः द्वयोः अकारयोः अतो गुणेति पररूपेण शुद्धे अकारे कृते मन्दुरुजः इति रूपं भवत्येव। एवञ्च व्यञ्जनस्य गुणे कृतेपि रूपसिद्धिर्भवति इति ग्रहणम् अनावश्यकमेव भवति इति चेत् तर्हि परमं मुख्यं प्रयोजनम् इदानीम् अत्र निरूप्यते भाष्यकारेण। सप्तम्यां जनेर्डः इत्युत्तरं पठिते अन्येष्वपि दृश्यते इति सूत्रे दृशिग्रहणस्य सर्वोपाधिव्यभिचारार्थत्वेन गम धातोरप्ययं डप्रत्ययः विधीयते। अंतगः पारगः इत्यादि रूपाणि अंतं गच्छति इत्यर्थे एवं पारं गच्छति इत्यर्थे अंतशब्दे उपपदे गम धातोः डप्रत्यये कृते अंतगम आ इति स्थिते इदानीं इको गुणोर्धी सूत्रे ग्रहणाभावे गम धातोः मकारस्य स्थाने गुणः उच्यमानः स्थानतान्तर्यात् ओकारः प्राप्नोति। यतः मकारस्य स्थानं भवति उपूपद्मानीयानाम् ओष्ठौ इति ओष्ठस्थानं। तथा गुणः ओकारः यः वर्तते तस्य स्थानमपि ओदौतोः कण्ठोष्ठ एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठम् इति ओष्ठस्थानम्। अतः मकार ओष्ठस्थानिक मकारस्य स्थाने नम ओष्ठस्थानिकः ओकारः आदेशः कर्तुं शक्यते। तदानीम् अनिष्टं रूपं स्यात्। तत्र अन्तगः इत्यादि रूपसाधनार्थं टिलोपसिद्ध्यर्थं च डित्वस्य आवश्यकता वर्तते इति डित्वसामर्थ्यात् व्यञ्जनस्य न गुणः न भवति इति कल्पयितुम् अशक्यम्। एवञ्च त्रीणि प्रयोजनानि प्रथमतः अत्र निरूप्य आकारस्य गुणनिवृत्त्यर्थं संध्याक्षरस्य गुणनिवृत्त्यर्थं विग्रहणस्य आवश्यकत्व अभावेपि व्यञ्जनस्य गुणनिवृत्त्यर्थं इको गुणवृद्धि सूत्रे विग्रहणम् आवश्यकमेव भवति इति निर्धारितम्। एवञ्च प्रथमतः विग्रहणम् आर् संध्याक्षर व्यञ्जन निवृत्त्यर्थम् इत्यत्र यानि त्रीणि प्रयोजनानि कथितानि तेषु अन्तिमं यत् वर्तते व्यञ्जनस्य गुणनिवृत्त्यर्थमिति तदेव प्रयोजनम् अत्र भाष्यकारेण सिद्धान्तरूपेण प्रदर्शितं वर्तते। अतः अत्र इको गुणवृद्धि सूत्रे इकः इति पदस्य आवश्यकता वर्तते एव इति भाष्ये निर्धारितमस्ति।